ओम श्री गुरुभ्यो नमः। ओम श्री गुरुभ्यो नमः। ओम श्री कृष्णाय परमात्मने नमः। ओ श्रीमद्भगवद्गीता अथ तृतीयोऽध्यायः कर्मयोगः। Very good. Now we are practicing chapter 3, 19th verse. Please repeat after me 3 times. Yes. तस्मादसक्तः सततम् तस्मादसक्तः सततं तस्मादसक्तः सततं तस्मादसक्तः सततं कार्यं कर्म समाचर कार्यं कर्म समाचर कार्यं कर्म समाचर कार्यं कर्म समाचर तस्मादसक्तः सततं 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 कार्यं कर्म समाचर One more time. तस्मादसक्तः सततं कार्यं कर्म समाचर असक्तो ह्याचरन् असक्तो ह्याचरन् असक्तो ह्याचरन् कर्म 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 परमाप्नोति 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 पूरुषः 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 परमाप्नोति पूरुषः परमाप्नोति पूरुषः परमाप्नोति पूरुषः परमाप्नोति पूरुषः असक्तो ह्याचरन् कर्म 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 परमाप्नोति पूरुषः. Good. Okay. One more time, will you tell? Yes, ma'am. असक्तो ह्याचरन् कर्म परमाप्नोति पूरुषः. Now we will say the entire shokam. Just tell 3 times. तस्मादसक्तः सततं कार्यं कर्म समाचर असक्तो ह्याचरन् कर्म परमाप्नोति पूरुषः तस्मादसक्तः सततं कार्यं कर्म समाचर असक्तो ह्याचरन् कर्म परमाप्नोति पूरुषः. तस्मादसक्तः सततं कार्यं कर्म समाचर असक्तो ह्याचरन् कर्म परमाप्नोति पूरुषः. तस्मादसक्तः सततं कार्यं कर्म समाचर असक्तो ह्याचरन् कर्म परमाप्नोति पूरुषः. तस्मादसक्तः सततं कार्यं कर्म समाचर असक्तो ह्याचरन् कर्म परमाप्नोति पूरुषः तस्मादसक्तः सततं कार्यं कर्म समाचर असक्तो ह्याचरन् कर्म परमाप्नोति पूरुषः. तस्मादसक्तः सततं कार्यं कर्म समाचर असक्तो ह्याचरन् कर्म परमाप्नोति पूरुषः. Very good. Enough.
Okay, Yes. very good practice. Okay. Hari Om Tat Sat. Hari Om. Yes.